नमस्ते प्रिय प्रेक्षकाः अत्र श्रीमद मेल्पत्तूर् नारायण भट्टवादेन विरचितात् श्रीमन्नारायणीयात् वराहावतारमिति 12 दशकात् समुद्धृतः अन्तिमः श्लोकः 10मः श्लोकः अहमत्र पठामि। अभ्युद्धरन्नदधरां दशनाग्रलक्तमुस्थाङ्गुराङ्गित इवाधिकबीभरात्मा उद्धूतघोरसलिलात् जलधेरुदञ्जन् क्रीडावराहवपुरीश्वर पाहि रोगात्। अथ श्लोकस्य पदच्छेदः अभ्युद्धरन् अथ धरां दशनाग्रलग्नमुस्थाङ्गुराङ्गितः अधिकपीवरात्मा उद्धूतघोरसलिलात् जलधेः उदञ्चन् क्रीडावराहवपुः ईश्वर पाहि रोगात्। अनन्तरं श्लोकस्य अन्वयः अथ दशनाग्रलग्नमुस्थाङ्गुराङ्गितः इव अधिकपीवरात्मा भवान् धराम् अभ्युद्धरन् उद्धूतघोरसलिलात् जलधेः उदञ्जन् क्रीडावराहवपुः ईश्वर त्वं मां रोगात् पाहि। अन्ते श्लोकस्य सारांशः च। भो जगदीश भूमिम् उद्धरन् मुस्थाङ्गुरः घोणो संलग्नमिव स्थूलशरीरः सन् उद्धूतजलाद् उन्नयन् आगच्छन्तं लीलावराहधारी भवान् मां रोगात् पालयतु। धन्यवादः।